संकटेनैव संकटम्। हे राम, एतत् संकटं सत्वरं निवारय। अधुना तु पर्याप्तं भूतम्। उज्ज्वला अवदत्। प्रतिदिनं सा सुदूरं जलं वाहयति स्म। स्नानादिकाः प्रातर्विधयः, वस्त्रक्षालनं, पाककार्यं तत्सहितानि नैकानि कार्याणि जलेन विना अशक्यानि एव। उज्ज्वलायाः दिनक्रमं दृष्ट्वा तस्याः पति भास्करः सदैव चिन्ताकुलः भवति स्म। किन्तु तौ अगतिकौ आस्ताम्। सद्यसदनात् बहिः निर्गमनं कुर्यात् इति तौ चिन्तयन्तः स्म। परं सर्वमेव अनुकूलं नैव घटति। भास्करः कौटुम्बिकन्यायालये लघुटङ्कलेखकः आसीत्। उज्ज्वला गृहे एव शालेयछात्रान् पाठयति स्म। तयोः द्वे कन्ये नवमी तथा दशमी कक्षायां पठतः स्म। एकदा उज्ज्वला वृत्तपत्रं पठितवती। तस्मिन् वृत्तपत्रे 4 विज्ञापनानि सा चिह्नाङ्कितं कृतवती। सायङ्काले भास्करः गृहम् आगतवान्। द्वे कन्ये अपि प्रत्यागच्छताम्। तदा उज्ज्वला अब्रवीत्, मध्याह्ने मया विज्ञापनचतुष्टयं चिह्नाङ्कितं कृतं। भवान् अपि पठतु। मह्यं तु सर्वाणि विज्ञापनानि अरोचन्त। आम्, विज्ञापनानि समीचीनानि इत्यत्र सम्पर्कक्रमाङ्कः अपि लिखितः। स्वस्य चलभाषेण एकस्मिन् क्रमाङ्के भास्करः सम्पर्कं कृतवान्। नमस्ते श्रीमन्, मम नाम भास्करः। वृत्तपत्रे मया भवदीयं विज्ञापनं पठितं। तद्विषये मया किञ्चित् वक्तव्यम्। क्षम्यतां महोदय, सम्प्रति कार्यव्यस्तोऽहं। तत् विज्ञापनम् अधुना भवत्कृते न उपयुक्तम्। एकेन सह अन्तिमः वार्तालापः भूतः। अस्तु, शुभरात्रि। प्रथमग्रासे मक्षिका। भास्करः किञ्चित् कुपितवान्, किन्तु उज्ज्वला तं शान्तं कृतवती। सर्वे कुटुम्बिनः भोजनं कृत्वा निद्रिस्ताः। भास्करः तु रात्रौ 2 वादनपर्यन्तं जागृतः आसीत्। एतादृशी महती जलसमस्या निवारणीया एव। सः तस्मिन्नेव चिन्तने निद्राधीनः। अन्यस्मिन् दिने यथानित्यं दिनक्रमः आरभत। सुदूरात् जलकुम्भान् आनीय उज्ज्वला क्षणद्वयपर्यन्तम् उपविष्टवती। तदा एकया कन्यया अनवधानेन एकः जलकुम्भः अधस्तात् पतितः। अयि मूर्खे, जलकुम्भं पातितवती। इदानीं पाककार्यं कथं करोमि? गच्छ, निर्गच्छ, स्वयमेव जलम् आनय अधुना। यावता जलं न आनयसि तावता पाककार्यं न भवति। दुःखिता कन्या रोदन्ती एव जलम् आनीतुं गतवती। प्रभातचलनोत्तरं गृहम् आगतः भास्करः कन्यां दृष्ट्वा दुःखितः। अनेन जलसङ्कटेन सः उद्विग्नः जातः। शीघ्रातिशीघ्रं सद्यसदनं त्यजेत् इति विचारः दृढीभूतः। सः अद्य न्यायालये विरामपत्रकं प्रेषितवान्। तदनन्तरं सः उज्ज्वलया सह समवदत्। सा अपि निजवर्तनात् दुःखिता। मध्याह्ने भोजनोत्तरं तौ प्रस्थितौ। विज्ञापनं पठित्वा एकस्मिन् गृहसङ्कुले आगतवन्तौ। तत्र विविधानि गेहानि 1 BHK, 2 BHK, 1 RK इत्यादयः। तेषु गेहेषु वृत्तपत्रे चिह्नाङ्कितं गेहं दृष्टं। तद् गेहं तालेन पिहितम् आसीत्। तदा भास्करः गेहस्वामिनं सम्पर्कं कृतवान्। गेहस्वामी आगतवान्। भास्करः, उज्ज्वला तेन सह अन्ते प्रविष्टवन्तौ। बहु सुन्दरं गेहम् आसीत्। प्रधानकक्षः, महानसः, शयनकक्षः, स्नानकक्षः। शयनकक्षस्य वातायनात् उज्ज्वलया अखिलं गृहसङ्कुलं दृष्टम्। उज्ज्वला तु अहृष्यत्। गेहं तु आसीत् एव शोभनं। तत्सहितं प्रमुखसमस्यायाः निवारणम् अपि भूतम्। गेहात् बहिः एका दकार्गलिका आसीत्। पेयजलव्यवस्था अपि शोभना आसीत्। वहिनी, गेहं कथमस्ति? इति गेहस्वामी अपृच्छत्। वा वा, साधु भोः, शोभनं गेहम्। आवाम् आनन्दितौ। केवलं केचन प्रश्नाः प्रष्टव्याः मया।
आम् आम् पृच्छतु। इत्यत्र विद्युत् व्यवस्थापनं तथा चलभाषसम्पर्कमर्यादा कथमस्ति? सुष्ठुः एव, नात्र संशयः। निवासाय कदा आगमिष्यन्ति भवन्तः? सत्वरम् आगच्छामः, उज्ज्वला सानन्दम् अवदत्। किन्तु तां दुर्लक्ष्य भास्करः पुनः अपृच्छत्, प्रतिमासं कियत् मूल्यं दातव्यं? तथा स्थिरनिधेः कति रूप्यकाणि? केवलं 20,000 रूप्यकाणि। प्रतिमासं 8,000 दातव्यानि। प्रथमं स्थिरनिधिमूल्यं ददातु, तदनन्तरं यथेच्छम् आगच्छन्तु इति गृहस्वामी। इदमाकर्ण्य भास्करः किञ्चित् संशयितः, किन्तु उज्ज्वलायाः आनन्दितमुखं प्रपश्य सः किमपि न उक्त्वा ततः प्रातिष्ठत्। उज्ज्वला अपि अन्वगच्छत्। तौ गृहं प्रत्यागतवन्तौ। कषायपेयं पीत्वा भास्करः अब्रवीत्, उज्ज्वले, तव आनन्दः सम्यक् एव, तथापि मया किञ्चित् वक्तव्यं। गेहं तु शोभनम् अस्ति, परं स्थिरनिधिः महत्तमः अस्ति। सा वाक्यम् अपूरयत्। न केवलं स्थिरनिधिः, अपि तु अन्ये घटकाः महत्त्वपूर्णाः। तत्र विद्युत् व्यवस्था नास्ति, केवलं शयनकक्षे एव चलभाषसम्पर्कमर्यादा विद्यते। महानसे वातायनं नास्ति। त्वमेव वदसि किल, महानसः वायुशून्यः अस्ति चेत् अनारोग्यं भवति। तद् गेहं बहु अस्वच्छमस्ति। नाथ, एते घटकाः अगण्याः खलु। मत्कृते तु एकमेव महत्त्वपूर्णं, यत् जलव्यवस्थापनं शोभनम् अस्ति। अस्तु, तर्हि कथय, लैट् बिल् कः दास्यति? गेहस्वामी उत गेहनिवासी? भास्करः पुनः अपृच्छत्। तत्तु गेहनिवासिना एव दातव्यम्। तत्र व्यजनानि तथा दण्डदीपाः न वर्तन्ते। ते अस्माभिः एव क्रेतव्याः। गृहं कः स्वच्छीकरोति? नाथ, तद् गृहं माससप्तकात् पूर्वं पिहितम् अस्ति। तत् अस्वच्छम् अस्ति, किन्तु परस्परसाहाय्येन वयं स्वच्छीकुर्मः। इदानीं भवतः प्रश्नावली समाप्ता वा? भास्करस्य प्रश्नानां समाधानं कृत्वा उज्ज्वला उदतिष्ठत्। बहिः आगत्य भास्करः गेहस्वामिनं सम्पर्कम् अकरोत्। तयोः सम्भाषणात् अनन्तरं केचन घटकाः स्पष्टीभूताः। गृहपालननिधि तथा विद्युद्देयकनिधि एतौ भास्करः दास्यति। गेहस्वामी अस्वच्छतायाः निवारणार्थं रङ्गलेपनं करिष्यति। किन्तु रङ्गलेपनस्य व्ययस्य विषये भास्करः पृष्टवान्। तदा गेहस्वामी दुर्लक्ष्यं कृतवान्। सर्वम् अस्पष्टम् एव प्रचलितं। तथापि भास्करः परिवारस्य आनन्दं प्रपश्य निर्णयं दृढीकृतवान्। अन्यद्युः गेहस्वामी रङ्गलेपनक्रियाम् आरब्धुं भास्करं स्थिरनिधिम् अयाचत्। सः तस्मै 20,000 रूप्यकाणां धनादेशम् अयच्छत्। प्रतिदिनं रङ्गलेपनक्रियायां पर्यवेक्षणं भास्करेण अपि करणीयम् इति गेहस्वामी कथितवान्। अतः भास्करः न्यायालयसमयस्य नियोजनं कृत्वा नवदायित्वे एकाग्रः भूतः। उज्ज्वला तस्य कृते खाद्यपात्रं प्रेषयति स्म। मासार्धोत्तरं रङ्गलेपनं पूर्णं भूतम्। अचिरात् एव सद्यसदनं त्यक्त्वा भास्करः सपरिवारं नूतनसदनम् आगच्छत्। गृहप्रवेशपूजनं भूतम्। उज्ज्वला तु अहृष्यत्। एतावद्व्ययात् तस्याः आनन्दः भास्करस्य कृते महत्तरः आसीत्। इदानीं सर्वेषां दिनचर्या परिवर्तिता। प्रथमदिने उज्ज्वला उषःकाले 4 वादने उत्थितवती। तदा तत् पूर्वसदनम् उत नूतनसदनम् इदं नैव अवगतं तया। तदा एका कन्या अवदत्, अम्ब, इदं नूतनं सदनम्, अत्र न किमपि जलसङ्कटम्। जलमिच्छसि चेत् दकार्गलिकया गृहाण, इदानीं सुखेन स्वपिहि। इदमाकर्ण्य उज्ज्वला अहृष्यत्। किञ्चित् कालात् अनन्तरं सर्वे जागरिताः। भास्करः प्रातर्भोजनं कृत्वा न्यायालयं प्रति प्रातिष्ठत्। 2 कन्ये अपि प्रातिष्ठताम्। उज्ज्वला दूरवाण्यां सानन्दं गीतानि शृण्वन्ती उपविष्टवती।
मध्याह्ने गेहस्वामी आगच्छत्। उज्ज्वला तस्य स्वागतं कृतवती। तस्य कृते कषायपेयं तथा च पृथुकान् दत्तवती। गेहस्वामी अब्रवीत्, मान्ये, भास्करमहोदयः कुत्र अस्ति? सः तु न्यायालयं गतवान्। कोऽपि सन्देशः अस्ति वा? आम्, श्वः अहं नगरात् बहिः गच्छामि। कृपया वित्तव्यवहारं चलभाषेण एव कुर्यात्। निश्चयेन कथयामि। श्रीमन्, भवता उपकृताः वयं। बहु शोभनं सदनमस्ति। एकदा भवान् सभार्या भोजनार्थम् आगच्छतु। आम् आम्, निश्चितम् आगच्छावः। अस्तु, पुनर्मिलामः। सायङ्काले भास्करः स्वस्य न्यायालयेन सुहृदा सह आगच्छत्। तं नूतनसदनम् अदर्शयत्। तस्य सुहृद् रमेशः तम् अवदत्, गृहं सुष्ठुः अस्ति। गेहस्वामी कः अस्ति? किं नाम? तस्य नाम श्रीधर घाणेकर। गेहस्वामिनः नाम आकर्ण्य रमेशः किञ्चित् आश्चर्यं कृतवान्। किञ्चित् कालात् अनन्तरं सः अल्पोपहारं कृत्वा बहिः आगतवान्। श्रीधरं सम्पर्कं कृतवान्। अरे श्रीधर, तव द्वितीयं सदनम् अवैधम् अस्ति वा? अस्य एव सदनस्य कृते त्वया न्यायालयात् अनुज्ञापत्रं याचितं वा? सत्यं वद, न चेत् तव अपराधं प्रकाशयामि। आम् आं भोः, इदमेव सदनमस्ति। किन्तु तेन सदनेन सह अधुना न किमपि कर्तव्यं। केवलं प्रतिमासं चलभाषेण 8 सहस्राणि लभे। श्रीधरः अवदत्। किन्तु कियत् अयोग्यमिदं। भास्करः मम सुहृत् अस्ति। सः सरलस्वभावी भद्रपुरुषः अस्ति। त्वं भास्करं शीघ्रमेव सर्वं कीर्तय। श्रीधर, शृणु श्रीधर, हलो श्रीधर। तयोः सम्भाषणं भास्करेण श्रुतं। सः वञ्चकाय श्रीधराय अक्षुभ्यत्। श्रीधरः दण्डनीय अपराधी अस्ति इति सः अवगतवान्। तत्सहितं सः रमेशम् अपि धन्यवादान् दत्तवान्। यदि रमेशः न अस्ति चेत् जलसङ्कटात् महत्तरं सङ्कटं मत्पुरतः आसीत्। किन्तु अधुना किं कुर्यात्? कुटुम्बीयान् किं ब्रूयात्? रमेशः व्यजानीत् यत् भास्करः जलसङ्कटेन त्रस्तः। अतः एव भास्करस्य कृते सः एकं सदनम् अपि अन्वेषितवान्। किन्तु नूतनसदनं प्राप्तम् इदम् आकर्ण्य सः तूष्णीभूतः।